अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 12 सर्गः। सतस्य मध्ये भवनस्य मारुति लता गृहान् चित्रगृहान् निशागृहान् जगाम सीतां प्रतिदर्शनोत्सुको न चैवं तां पश्यति चारुदर्शनाम्। सचिन्तयामास ततो महाकपिप्रियामपश्यन् रघुनन्दनस्य ताम्। ध्रुवं हि सीता म्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली। स राक्षसानां प्रवरेण जानकी स्वशीलसंरक्षण तत्परा सती। अनेन नूनं प्रतिदुष्टकर्मणा हता भवेद्धार्य पते परे स्थिता। विरूपरूपा विकृता विवर्चसा महानना दीर्घविरूपदर्शनाः। समीक्ष सा राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा। सीतामदृष्ट्वा ह्यनवाप्य पौरुषम् विहृत्य कालं सह वानरैश्चिरम्। न मेस्ति सुग्रीव समीपगा गतिः सुतीक्ष्णदण्डो बलवान् च वानरः। दृष्टमन्तःपुरं सर्वं दृष्टा रावणयोषितः। न सीता दृश्यते साध्वी वृथा जातो मम श्रमः। किं नु मां वानराः सर्वे गतं वक्ष्यन्ति सङ्गताः। गत्वा तत्र त्वया वीर किं कृतं तद्वदस्व नः। अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजाम्। ध्रुवं प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने। किं वा वक्ष्यति वृद्धश्च जाम्बवानाङ्गदच्च सः। गतं पारं समुद्रस्य वानराच्च समागताः। अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम्। अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। करोति सफलं जन्तो कर्म यत्तत् करोति सः। तस्मादनिर्वेदकृतं यत्नं चेष्टेऽहमुत्तमम्। भूयास्तवद्विचेष्यामि देशान् रावणपालितान्। आपानशाला विचितास्तथा पुष्पगृहाणि च चित्रशालाश्च विचिता भूय क्रीडागृहाणि च निष्कुटान्तररथ्याश्च विमानानि च सर्वशः। भूयास्तत्र विचेष्यामि न यत्र विचयः कृतः। इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे। भूमि गृहान् चेच्च गृहान् गृहाति गृहकानपि। उत्पतन् निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः। आपवृण्वंश्च द्वाराणि कपाटन्यवघाटयन्। प्रविशन् निष्पतन् चापि प्रवतन् नुतपन्नपि। सर्वमप्यवकाशं स विचचार महाकपिः। चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते। रावणान्तःपुरे तस्मिन् यं कपिर्न जगामसः। प्राकारान्तररथ्याश्च वेदिकाश्चैत्य संश्रयाः। दीर्घिका पुष्करिण्यश्च सर्वं तेनावलोकितम्। राक्षस्यो विविधाकारा विरूपा विकृतास्तदा। दृष्टा हनुमता तत्र न तु सा जनकात्मजा। रूपेण प्रतिमा लोके वरा विद्याधरस्त्रियः। दृष्टा हनुमता तत्र न तु राघवनन्दिनी। नागकन्यावरारोः पूर्णचन्द्रनिभाननाः। दृष्टा हनुमता तत्र न तु सीता सुमध्यमा।
प्रमच्य राक्षसेन्द्रेण नागकन्या बलाद्धृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी सोपश्यन्तां महाबाहुः पश्यञ्चान्यवरस्त्रियः विषसादमुहुर्धीमान् हनुमान् मारुतात्मजः उद्योगं वानरेन्द्राणं प्लवनं सागरस्य च व्यर्थं वीक्ष्यानलिसुताश्चिन्तां पुनरुपागमत् अवतीर्य विमानाच्च हनुमान् मारुतात्मजः चिन्तामुपजगामाथा शोकोपहतचेतनः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 12 सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 13 सर्गः। विमानात्तु सुसंक्रम्य प्राकारं हरियूथपः हनुमान् वेगवानासीत् यथा विद्युद्गणान्तरे सम्परिक्रम्य हनुमान् रावणस्य निवेशनात् अदृष्ट्वा जानकीं सीताम् अब्रवीद्वचनं कपिः भूयिष्ठं लोलिता लङ्का रामस्य चरता प्रियम् न हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनाम् पल्वलानि तटाकानि सरांसि सरितस्तथा नद्योऽनुपवानान्ताश्च दुर्गाश्च धरणीधराः लोलिता वसुधा सर्वा न तु पश्यामि जानकीम् इह सम्पातिना सीता रावणस्य निवेशने आख्याता गृध्रराजेन न च पश्यामि तामहम् किं नु सीताथा वैदेही मैथिली जनकात्मजा उपतिष्ठेत विवसा रावणं दुष्टचारिणम् क्षिप्रमुत्पततो मन्ये सीतामादाय रक्षसः बिभ्यतो रामबाणानाम् अन्तरा पतिता भवेत् अथवा ह्रियमाणायाः पतिसिद्धिनिवेशिते मन्ये पतितमार्याया हृदयं प्रेक्ष्य सागरम् रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये विशालाक्ष्यात् कयक्तं जीवितमार्यया उपर्युपरि वानूनं सागरं क्रमतस्तदा विशेष्टमाना पतिता समुद्रे जनकात्मजा अहो क्षुद्रेण वानेन रक्षन्ति शीलमात्मनः अबन्धुर्भक्षिता सीता रावणेन तपस्विनी अथवा राक्षसेन्द्रस्य पत्नीभिरसिते क्षणा अदुष्टा दुष्टभावाभिर्भक्षिता सा भविष्यति सम्पूर्णचन्द्रप्रतिमं पद्मपत्रनिवेक्षणम् रामस्य ध्यायति वक्तं पञ्चत्वं कृपणागता हा रामण लक्ष्मणेत्येवं हा योच्ये चेति मैथिली विलप्य बहुवैदेही न्यस्तदेहा भविष्यति अथवा निहिता मन्ये रावणस्य निवेशने नूनं लालप्यते सीता पञ्जरस्तेव सारिका जनकस्य सुता सीता रामपत्नी सुमध्यमा कदमुत्पलपत्राक्षी रावणस्य वशं व्रजेत् विनिष्टा वा प्रणष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदयितुं क्षमम् निविद्यमाने दोषा स्यात् दोषास्य धनिवेदने कदन्न खलु कर्तव्यं विषमं प्रतिभाति मे अस्मिन्नेवं गते कार्ये
प्राप्तकालं क्षमं च किं भवेदिति मतं भूयो हनुमान् प्रविचारयत्। यदि सीतामुद्दृष्ट्वाहं वानरेन्द्रपुरीमितः गमिष्यामि ततः को मे पुरुषार्थो भविष्यति। ममेदं लङ्घनं व्यर्थं सागरस्य भविष्यति। प्रवेशश्चैव लङ्कायां राक्षसानां च दर्शनम्। किं मां वक्ष्यति सुग्रीवो हरयो वा समागताः किष्किन्धां समनुप्राप्तुं तौ वा दशरथात्मजौ। गत्वा तु यदि काकुत्स्थं वक्ष्यामि परमप्रियं न दृष्टेति मया सीता ततस्य क्षति जीवितम्। परुषं दारुणं क्रूरं तीक्ष्णमिन्द्रियातापनं सीतानिमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति। तन्तु कृच्छगतं दृष्ट्वा पञ्चत्वगतमानसं वृषानुरक्तो मेधावी न भविष्यति लक्ष्मणः। विनष्टौ भ्रातरौ श्रुत्वा भरतोऽपि मरिष्यति। भरतं च मृतं दृष्ट्वा शत्रुघ्नो न भविष्यति। पुत्रान् मृतान् समीक्षथा न भविष्यन्ति मातरः। कौसल्या च सुमित्रा च कैकेयी च न संशयः। कृतघ्नः सत्यसन्धश्च सुग्रीवाप्लवगाधिपः रामं तदागतं दृष्ट्वा ततस्य क्षति जीवितम्। दुर्मना व्यतिता दीना निरानन्दा तपस्विनी पीडिता भर्तृशोकेन रुमाच्चक्षति जीवितम्। वालिजेन तु दुःखेन पीडिता शोककर्षिता पञ्चत्वं च गते राज्ञी तारापि न भविष्यति। माता पित्रोर्विनाशेन सुग्रीवव्यसनेन च कुमारोऽप्यङ्गदः कस्मात् धारयिष्यति जीवितम्। भर्तृजेन तु दुःखेन ह्यभिभूता वनौकसः शिरांश विहनिष्यन्ति तलैर्मुष्टिभिरेव च। सान्त्वनेनानुप्रधानेन मानेन च यशस्विना लालिता कपिराजेन प्राणांस्त्यक्षिन्ति वानराः। न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडामनुभविष्यन्ति समेत्य कपिकुञ्जराः। सुपुत्रधारा समाचार भर्तृव्यसन पीडिताः शैलाग्रेभ्यः पतिष्यन्ति समेत्य विषमेषु च। विषमुद्बन्धनं वापि प्रवेशं ज्वलनस्य वा उपवासमधोशस्त्रं प्रचरिष्यन्ति वानराः। घोरमारोधनं मन्ये गते मयि भविष्यति। इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसां सोऽहं नैव गमिष्यामि किष्किन्धां नगरीमितः। न च शक्ष्याम्यहं दृष्टं सुग्रीवं मैथिलीं विना। मय्यः गच्छति चेहास्ते धर्मात्मनौ महारथौ आशयातौ धरिष्येते वानराच्च मनस्विनः। हस्तादानो मुखादाना नियतो वृक्षमूलिकः वानप्रस्थो भविष्यामि ह्यदृष्ट्वा जनकात्मजां। सागरानुपजे देशे बहुमूलफलोदके चिन्तां कृत्वा प्रवेक्ष्यामि समिद्धमरणीसुतम्। उपविष्टस्य वा सम्यक् लिङ्गनीं साधुयिष्यतः शरीरं भक्षयिष्यन्ति वायसा स्वापदानि च। इदं महर्षिभिर्दृष्टं निर्याणमिति मे मतिः। सम्यगापा प्रवेक्ष्यामि
न चेत् पश्यामि जानकीम् सुजातमूला सुभुगा कीर्तिमाला यशस्विनी प्रभग्ना न चिरारात्रियम् मम सीतामपश्यतः तापसो वा भविष्यामि नियतो वृक्षमूलिकः नेता प्रतिगमिष्यामि तामुदृष्ट्वासि ते क्षणाम् यदि तप्रतिगच्छामि सीतामनधिगम्यताम् अंगदः सहितैः सर्वैर्वानरैर्न भविष्यति विनाशे बहवो देशा जीवान् भद्राणि पश्यति तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवितसङ्गमः एवं बहुविधं दुःखं मनसा धारयन्मुहुः नाजगच्छ तथा पारं शोकस्य कपि कुञ्जरः रावणं वा वदिष्यामि दशग्रीवं महाबलं काममस्तु हृता सीता पश्चाचीर्णं भविष्यति अधवैनं समित्क्षिप्य उपर्युपरि सागरम् रामयोपहरिष्यामि पशुं पशुपतेरिव इति चिन्तां समापन्नं सीतामनिदगम्यताम् ध्यानशोकपरीतात्मा चिन्तयामास वानरः यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीम् तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः सम्पाति वचनाच्चापि रामं युध्यानयाम्यहम् अपश्यन् राघवो भार्यं निर्दहेत् सर्ववानरान् इहैव नियताहारा वत्स्यामि नियन्तेन्द्रियः न मत्कृते विनश्येयुं सर्वे ते नरवानराः अशोकवनिका चेयं दृश्यते या महाद्रुमा इमामधिगम्यासि न हीयं विचिता मया वसून् रुद्रांस्तथा दिव्यान् अश्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः जित्वा तु राक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय यथा सिद्धं तपस्विने समूहूर्तमिव ज्ञात्वा चिन्तावघ्रदितेन्द्रियः उदितिष्ठन् महातेजा हनुमान् मारुतात्मजः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्मै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः सतेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुतिः दितः सर्वा समालोक्य ह्यशोकवनिकां प्रति स गत्वा मनसा पूर्वम् अशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका चिन्त्या सर्वसंस्कार संस्कृता रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् भगवानपि सर्वात्मा नातिक्षोभं प्रवाति वै संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं मे संविद्यास्यन्ति देवासर्षिगणास्विहा ब्रह्मा स्वयं भूर्भगवान् देवाश्चैव दिशन्तु मे सिद्धिमग्निश्च वायुश्च पुरहूतश्च वज्रभृत् वरुणः पाशहस्तश्च सोमादित्यौ तथैव च अश्विनौ च महात्मनौ मरुतः सर्व एव च सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्ये ह्यदृष्ट्वा पथिगोचराः
तदन्नसं पाण्डुरदं तमव्रणं शुचिस्मितं पद्मपालाशोलोचनम् द्राक्षे तद्धार्यावदनं कदान्वहम् प्रसन्नतारादिपत्युल्दर्शनम् क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणालङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कथं नु मे दृष्टिपतिज्य सा भवेत्। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे त्रयोदश सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे चतुर्दश सर्गः। समुहूर्तमिव ज्ञात्वा मनसा चादिगम्यताम् अवप्लुतो महातेजा प्राकारं तस्य वेश्मनः स तु संहृष्ट सर्वाङ्गा प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तादौ ददर्श विविधान् द्रुमान् सालानशोकान् भव्याञ्च चम्पकाच्च सुपुष्पितान् उद्धालकान् नागवृक्षान् चातन् कपिमुखानपि आदाम्रवनसञ्चान्नां लताशतसमावृतां ज्यामुक्त इव नारा च पुप्लवे वृक्षवाटिकाम् स प्रविश्य विचित्रां तां विहगैर्विनादितां राजतैः काञ्चनैश्चैव पादपैः सर्वतो वृतां विहगैर्मृगसङ्गैश्च विचित्रां चित्रकाननाम् उदितादित्य सङ्कासां ददर्श हनुमान् कपिः वृत्तां नानाविधैर्वृक्षैः पुष्पोपगफलोपगैः कोकिलैर्भृङ्गराजैश्च मत्तैर्नित्यनिवेशितां प्रवुष्टमनुजे काले मृगपक्षिसमाकुले मत्तबर्हिणसङ्गुष्टां नानाद्विजगणायुतां मार्गमाणो वरारोहां राजपुत्रीमनिन्दितां सुखप्रसुप्तान् विहगान् बोधयामास वानरः उत्पतद्भिर्द्विजगणैः पक्षैः सालाः समाहताः अनेकवर्णा विविधा मुमुञ्च पुष्पवृष्टयः पुष्पावकीर्णः शुशुभे हनुमान् मारुतात्मजः अशोकवनिका मध्ये यथा पुष्पमयो गिरिः दिशः सर्वा प्रधावन्तं वृक्षषण्डगतं कपिं दृष्ट्वा सर्वाणि भूतानि वसन्त इति मेनिरे वृक्षेभ्यः पतितैः पुष्पैरवकीर्णा पृथग्विधैः रराज वसुधा तत्र प्रमदेव विभूषिता तरस्विना ते तरसाभिप्रकम्पिताः कुसुमानि विचित्राणि ससृज कपिना तथा निर्धूतपत्रशिखरा शीर्ण पुष्पफलाद्रुमाः निक्षिप्तवस्त्राभरणा धूता इव पराजिताः हनुमता वेगवता कम्पितास्तेन गोत्तमा पुष्पवर्णफलान्यासु मुमुञ्च पुष्पशालिनः विहाङ्गसङ्गैर्हीनास्ते स्कन्दमात्राश्रया द्रुमाः बभूवुरगमा सर्वे मारुतेनेव निर्धुताः निर्धूतककेशी युवतिः युधा मृतितवर्णका निष्पीतसुभदं तोष्टी नखैर्दन्तैश्च वीक्षता तदालाङ्गूलहस्तैश्च चरणाभ्यां च मर्दिता बभूवाशोकवनिका प्रभगन्नवरपादपा
महालतानां धामानि व्यदमत्तरसा कपिः यदा विन्ध्यस्य मेघजालानि मारुतः स तत्र मणिभूमिश्च राजती च मनोरमा तदा काञ्चन भूमिश्च ददर्श विचरन् कपिः वापिच्च विविधाकारा पूर्णा परमवारिणा महैर्हैर्मणिसोपानै उपपन्नस्तस्तदः मुक्ता प्रवालिसिकता स्फाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिच्चित्रैर्तीरुजैरुपशोभिताः पुल्लपद्मोत्पलवना चक्रवाकोपकूजिताः नच्चूहरुतसङ्गुष्टा हंससारासनाधिताः दीर्घाभिर्द्रुमयामयुक्ताभिः सरिद्भिश्च समन्ततः अमृतोपमतो याभिः शिवाभिरुपसंस्कृताः लताशतैरवतता सन्तानकसमावृताः नानागुल्मावृतघना करिवीरकृतान्तराः ततोऽम्बुदरसङ्काशम् प्रबुद्धशिखरं गिरिं विचित्रकूटं कूटैश्च सर्वतः परिवारितम् शिलागृहैरवतन्तं नानावृक्षैः समावृतम् ददर्श हरिशार्दूलो रम्यं जगति पर्वतम् ददर्श च नागात् तस्मात् नदीं निपतितां कपिः अङ्कादिव समुत्पत्य प्रियस्य पतितां प्रियां जले निपतिताग्रैश्च पादपैरुपशोभितां वार्यमणामिव क्रुद्धां प्रमदां प्रियबन्धुभिः पुनरावृत्ततोयां च ददर्श स महाकपिः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां तस्या दूरात् सपद्मन्या नानाद्विजगणायुताः ददर्श हरिशार्दूलो हनुमान् मारुतात्मजः कृत्रिमां दीर्घिकां चापि पूर्णां सीतेन वारिणा मणिप्रवरसोपानां मुक्तासिकतशोभितां विविधैर्मृगसङ्घैश्च विचित्रां चित्रकाननां प्रसादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा काननैः कृत्रिमैश्चापि सर्वतः समलङ्कृताम् ये केचितापदपास्तस्त्र पुष्पोपगफलोपगाः सच्चत्राः सवतिर्धिकाः सर्वे सौवर्णवेदिकाः लता प्रतानैर्बहुभिः पर्णैश्च बहुभिर्वृताम् काञ्चनीं सिंसुपामेकां ददर्श हनुमान् कपिः वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः सोपश्यधू भूमिभागञ्च गर्तप्रसवाणिनि च सुवर्णवृक्षानपरान् ददर्श सखिसन्निभान् तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः अमन्यत तथा वीरः काञ्चनोऽस्मिति वानरः तां काञ्चनैस्तरुगुणैर्मारुतेन च विजितां किङ्किणीशतनिर्घोषां दृष्ट्वा विस्मयमागमत् सपुष्पिताग्रां रुचिरां तरुणाङ्कुरपल्लवां तमारुह्य महाबाहु सिंसुपां पर्णसंवृताम् इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इते चेत्रश्च दुःखार्तां सम्पतं तीं यदृच्छया अशोकवनिका चेयं दृढं रम्या दुरात्मनः
चम्पकैश्चन्दनैश्चापि वकुलैश्च विभूषिता इयं च नलिनी रम्या द्विजसङ्घनिषेविता इमां सा राममहिषी नूनमेष्यति जानकी सा राम महिषी राघवस्य प्रिया सती वनसञ्चारकुशला नूनामेष्यति जानकी अथवा मृगसाभाक्षी वनस्यास्य विचक्षणा वनमेष्यति सारेह्या रामचिन्तानुकर्षिता रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासे रता नित्यम् एष्यते वनचारिणी वने चरणां सततं नूनं सृहयते पुरा रामस्य दयिता भार्या जनकस्य सुता सती सन्ध्याकालमनस्यामा ध्रुवमेष्यति जानकी नदीं चेमां शिवजलां सन्ध्याते वरवर्णिनी तस्याच्चाप्यनुरूपेयम् अशोकवनिका शुभा शुभाया पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता यदि जीवति सा देवी तारादिपनिभानना आगमिष्यति सावस्यम् इमां शिवजलां नदीम् एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् अवेक्षमाणस्य ददर्श सर्वम् सुपुष्पिते पर्णगणे निलीनः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 14 सर्गः। जय श्रीराम।